मातापितृमातामभूतायै नमः। मम कामेशज्ञानसौभाग्यमार्गदयान्नदायै नमः। मम माणिक्यमुकुटाकारजानुद्वयै नमः। मम पिञ्जाणमणिमञ्जीरपण्डितश्रीवदाम्बुजायै नमः। मम हरादिमन्दगमनायै नमः। मम महालावण्यसेवकयै नमः। मम सर्वारुणायै नमः। रङ्गनाथाय नमः। मम ज्वालामाणिकाक्षत्रमणिप्राकाराक्षराय नमः। मम विचाराक्रमागौरिकश्रुतमक्षरकण्ठध्वभागधारिणे नमः। मूलपुत्राय नमः। मूलपुत्रकं मूलकूटते कलेवराय नमः। मम कुलापदेवताय नमः। मम ब्राह्मणाय नमः। विष्णुचन्द्रभेदिने नमः। आज्ञाकान्द्राय नमः। विष्णुचन्द्रभेदिने नमः। विधाताराय नमः। विधाताराय नमः। विष्णुचन्द्राय नमः। लक्ष्याय नमः। नित्यश्रद्धाय नमः। नित्यश्रद्धाय नमः। निरञ्जाय नमः। निन्द्राय नमः। निर्मोहाय नमः। मोहनाय नमः। निर्ममाय नमः। नन्दाहन्त्रे नमः। पापाय मङ्गलाय नमः। दुर्गदाय नमः। द्रवेन्द्राय नमः। द्रवये नमः। द्रवेन्द्राय नमः। द्रवेन्द्राय नमः। द्रवेन्द्रगोपाय नमः। ब्रह्मण्ये नमः। महेश्वराय नमः। महादेवाय नमः। हरे नमः। प्रियाय नमः। वन्दे नमः। जयदात्रिकाय नमः। गुप्ताय नमः। प्राच्यात्रिकाय नमः। दुर्गाय नमः। सर्वावस्थाविदाय नमः। दृष्टिकर्त्रे नमः। ब्रह्मरूपाय नमः। गोप्त्रे नमः। गोविन्दरोहिण्ये नमः। संहारग्रहाय नमः। पञ्चकृत्यपरायणाय नमः। भानुमण्डलमध्यस्थाय नमः। उन्मेष विपन्न भवनावल्ये नमः। नमः पुरुषार्थप्रदाय नमः। पूर्णाय नमः। भोगिन्ये नमः। भुवनेश्वराय नमः। अम्बिकाय नमः। नादनिधनाय नमः। ब्रह्मेन्द्रदेवताय नमः। नारायणाय नमः। नादरूपाय नमः। नमः रुद्राय नमः। रक्षाकराय नमः। मंगलाय नमः। नमः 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 नमः।